श्रीदुर्गा चन्द्रकलास्तुति। ध्यानम् उमाकान्ते रमाकान्ते येषामासीन्मतिः समा नमामि दीक्षितेन्द्रांस्थान् न्यष्टकविशारदाम्। वेदो हरीश्वरस्तुत्यां विहत्रीं विन्ध्यभूधरे हरप्राणेश्वरीं वन्दे हन्त्रीं विबुधविद्विषाम्। अभ्यर्थनेन सरसीरुहसम्भवस्य त्यक्त्वोदिता भगवत्क्षिपिधानलीलां विश्वेश्वरी विपदपाहमने पुरस्तात् माता ममास्तु मधुकैटभयोर्निहन्त्री। प्राङ्निर्जरेषु निहतैर्निजशक्तिलेशैः एकीभवद्भिरुदिताखिललोकगुप्त्यै सम्पन्नशस्त्रनिकरा च तदायुधस्त्यैः माता ममास्तु महिषान्तकरी पुरस्तात्। प्रालेयशैलतनया तनुकान्तिसम्पत् कोशोदिता कुवलयच्छविचारुदेहा नारायणी नमदभीप्सितकल्पवल्ली सुप्रीतिमावहतु शुम्भनिशुम्भहन्त्री। विश्वेश्वरीति महिषान्तकरीति यस्याः नारायणीत्यपि च नामभिरङ्कितानि सूक्तानि पङ्कजभुवा च सुरर्षिभिश्च दृष्टानि पावकमुखैश्च शिवां भजेताम्। उत्पत्तिदैत्यहननस्तवनात्मकानि संरक्षकान्यखिलभूतहिताय यस्याः सूक्तान्यशेषनिगमान्तविधः पठन्ति तां विश्वमातरमजस्रमभीष्टवीमि। एवै प्रचित्तपुनरुत्थितशुम्भमुख्यैः दुर्भिक्षघोरसमयेन च कारितासु आविष्कृतास्त्रिजगदार्थिषु रूपभेदाः तैरम्बिका समभिरक्षतु मां विपद्भ्यः। सूक्तं यदीयमरविन्दभवादिदृष्टम् आवर्त्य देव्यनुपदं सुरतः समाधिः द्वावप्यवापतुरभीष्टमनन्यलभ्यं तामादिदेवतरुणीं प्रणमामि मूर्ध्ना। माहिष्मतीतनुभवं च रुरुञ्च हन्तुम् आविष्कृतैर्निजरसादवतारभेदैः अष्टादशाहतनवाहतकोटिसङ्ख्यैः अम्बा सदा समभिरक्षतु मां विपद्भ्यः। एतच्चरित्रमखिलं लिखितं हि यस्याः सम्पूजितं सदन एव निवेशितं वा दुर्गञ्च तारयति दुस्तरमप्यशेषं श्रेयः प्रयच्छति च सर्वमुमां भजेताम्। यत्पूजनस्तुतिनमस्कृतिभिर्भवन्ति प्रीताः पितामहरमेश हरास्त्रयोऽपि तेषामपि स्वकगुणैर्ददती वपुंषि तामीश्वरस्य तरुणीं शरणं प्रपद्ये। कान्तारमध्यदृढलग्नतया वसन्नाः मग्नाश्च वारिधिजले रिपुभिश्च रुद्धाः यस्याः प्रपद्य चरणौ विपदस्तरन्ति सा मे सदास्तु हृदि सर्वजगत्सवित्री। बन्धे वधे महति मृत्युभये प्रसक्ते वित्तक्षये च विविधेय महोपतापे यत्पादपूजनमिह प्रतिकारमाहुः सा मे समस्तजननी शरणं भवानी। बाणासुरपहितपन्नगबन्धमोक्षः तद्बाहुदर्पदलना दुषया च योगः। प्राद्युम्निनाधृतमलभ्यत यत्प्रसादात् सा मे शिवा सकलमप्यशुभं क्षिणोतु। पापः पुलस्त्यतनयः पुनरुत्थितो माम् अद्यापि हर्तुमयमागत इत्युदीतं यत्सेवनेन भयमिन्दिरयावधूतं तामादिदेवतरुणीं शरणं गतोऽस्मि। यद्ध्यानजं सुखमवाप्यमनन्तपुण्यैः साक्षात्तमच्युतपरिग्रहमाश्ववापुः गोपाङ्गनाः किल यदर्चनपुण्यमात्राः सा मे सदा भगवती भवतु प्रसन्ना। रात्रिं प्रपद्य इति मन्त्रविदः प्रपन्नान् उद्बोध्य मृत्युवधिमन्यफलैः प्रलोभ्य बुद्धा च तद्विमुखतां प्रतनं नयन्तीम् आकाशमादिजननीं जगतां भजेताम्। देशकालेषु दुष्टेषु दुर्गा चन्द्रकलास्तुतिः सन्ध्ययोरनुसन्ध्येया सर्वापद्विनिवृत्तये। इति श्रीमदप्पयदीक्षितविरचिता दुर्गाचन्द्रकलास्तुतिः।